ॐ ग्लौं गं गणपते नमः श्रीगुरुभ्यो नमः अन्दर्कि नमस्कारं श्रीगणेशभुजङ्गं रणक्षुद्रघण्टानिनादाभिरामं चलत्ताण्डवोत्तण्डवत्पद्मतालं लसत्तुं दिलां गोपरिव्यालहारं गणाधीशमेसानसूनं तमीडे ध्वनित्वं स वीणालयोल्लासिवक्त्रं स्फुरच्छुण्डदण्डोल्लसद्बीजपूरं गलत्तर्पसौगन्ध्यलोलालिमालं गणाधीशमीशानसूनं तमीडे प्रकाशज्जपारक्तरत्नप्रसूनप्रवालप्रभातारुणज्योतिरेकं प्रलम्बोदरं वक्त्रतुण्डैकदन्तं गणाधीशमीसानसूनं तमीडे विचित्रस्फुरत्रत् नमाला किरीटं किरीटोल्लसच्चन्द्ररेखा विभूषं विभूषैकभूषं भवत्वं सहेतुं गणाधीशमीशानसूनं तमीडे उदं चद्भुजावल्लरीदृश्यमूलोच्चलद्भ्रूलताविभ्रमभ्राजदक्षम् मरुत्सुन्दरी चामरै सेव्यमानं गणाधीशमीशानसूनं तमीडे स्फुरन्निष्ठुरालोलपिङ्गाक्षितारं कृपाकोमलोदारलीलावतारं कलाभिन्दुगं गीयते योगिवर्त्यैर्गणाधीशमीशानसूनं तमीडे यमेकाक्षरं निर्मलं निर्विकल्पं गुणातीतमानन्दमाकारशून्यं परम्पारमोङ्कारमाम्नायगर्भं वदन्ति प्रगल्भं पुराणं तमीडे शान्ताय चा तुभ्यं नमो विश्वकर्त्रे च हर्त्रे च तुभ्यं नमोऽनन्तलीलाय कैवल्यभासे नमो विश्वबीजप्रसीदे सूनो इमं सुस्तवं प्रातुरुद्धाय भक्त्या पटेत्यस्तु मर्त्यो लभेत् सर्वकामान् गणेशप्रसादेन सिध्यन्ति वाचो गणेशे विभौ दुर्लभं किं प्रसन्ने इति श्रीमच्छङ्कराचार्यकृत శ్రీ గణేష భుజంగం ఇప్పటి వరకు ఈ వీడియో విన్నందుకు ధన్యవాదాలు ఇలాంటి వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి బెల్ బటన్ని యాక్టివేట్ చేసుకోండి